श्रीगुरुभ्यो नमः हरिः ओम् दशकं 27 अमृतमदनम् in this dashakam totally we have 11 slokas. All 11 slokas you have to sing in Kalyatam ragam. Durvasaha suravani tapta divyamalyam shakraya swayamupadaya tatra bhuyaha नागेन्द्र प्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वदितर देवतांशजानां शापेन प्रथित जरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्मात्यैः स्तुतमकिमा चिरं तदानीं प्रातुष्यन् वरद पुरः परेण धाम्ना हे देवादितिज कुलैर्विधाय सन्धिं पीयूषं परिमथ तेति पर्यशास्त्वं सन्धानं कृतवति दानवैसुरौघे मन्थानं नयति मदेन मन्दराद्रिम् भृष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ आधाय द्रुतमथ वासुकिं वरत्रां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथन विधौ सुरैस्तैः व्याजात्वं भुजग मुखे करोस्सुरारीन् सुब्धाद्रौ क्षुभित जलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यथित तमेषु तत्प्रियैषी प्राणैषीः कमठतनुं कठोरपृष्ठां वज्रादिस्थिरतर कर्परेण विष्णो विस्तारात् परिगदलक्षयोजनेन अम्भोधेहे गुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधर नाथमुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितय गणेऽपि शर्पराजे वैवश्यं परिशमयन् अविवृधस्तान् उद्दाम भ्रमण जवोन्नमद्गिरीन्द्र न्यस्तैकस्थिरतर हस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदाद् उद्भ्रान्ता नुनुवुः उपातपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देववारिवाहाः प्रावर्षन् अमरगणान् न दैत्यसङ्घान् उद्भ्राम्यद्भहुतिमि नक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुग कृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द कृष्ण गुरुवायूरप्पा चरणम्।